श्रीरंगैस्तुष्टुभागं स्वस्तनोभिः व्यशेमदेवहितं यदायुः स्वस्ति नो इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमान् अववक्तारम् अवशोदारम् अवधातारम् अवानुदानम् अवशिष्यम् अवपुरस्तात् अवपश्चात्तात् अवोत्तरत्तात् अवदक्षिणत्तात् अवचोर्दत्तात् अवधारत्तात् सर्वतो मां पाहि पाहि समान्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्त्वातिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यमास्त्वं ब्रह्म भुवस्वरों घनादिपूर्वमुच्चार्य वर्णदीं सदान्तरमनुस्वारपरतरार्धेन्दुलसितं तारेण रुद्धं एतत्त्वमनुस्वरूपं घकारो पूर्वरूपं आकारो मध्यमरूपं अनुस्वराश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहितसन्धिः सैषा गणेश विद्या गणकर्षि निचुत् गायत्रीश्चन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आदिभूतान्तसुष्यादौ प्रकृते पुरुषत्वरम् एवं ध्यायते यो नित्यं स योगी योगिनावरः नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः।